नवम सर्गः संकुलान्तः पुरम्। तस्यालयवरिष्ठस्य मध्ये विपुलमायतं ददर्श भवनश्रेष्ठं हनुमान् मारुतात्मजः। अर्धयोजनविस्तीर्णमायतं योजनं हि तत् भवनं राक्षसेन्द्रस्य बहुप्रासादसंकुलम्। मार्गमाणस्तु वैदेहीं सीतामायतलोचनां सर्वतः परिचक्राम हनुमानरिसूदनः। उत्तमं राक्षसावासं हनुमानवलोकयन् आससादाधलक्ष्मीवान् राक्षसेन्द्रनिवेशनम्। चतुर्विषाणैर्द्विरदैस्त्रिविषाणैस्तथैव च परिक्षिप्तमसम्बाधं रक्ष्यमाणमुदायुधैः। राक्षसीभिश्च पत्नीभिः रावणस्य निवेशनम् आहृताभिश्च विक्रम्य राजकन्याभिरावृतम्। तन्नक्रमकराकीर्णं तिमिङ्गलजुषाकुलं वायुवेगसमादूतं पन्नगैरिव सागरम्। या हि वैश्रवणे लक्ष्मीर्या चेन्द्रे हरिवाहने सा रावणगृहे सर्वानित्यमेवानपायिनी। या च राज्ञः कुबेरस्य यमस्य वरुणस्य च तादृशी तद्विशिष्टा वा बुद्धिरक्षो गृहेष्विह। तस्य हर्मस्य मध्यस्थं वेश्म चान्यत् सुनिर्मितं बहुनिर्यूहसङ्कीर्णं ददर्श पवनात्मजः। ब्रह्मणो अर्धे कृतं दिव्यं दिवि यद्विश्वकर्मणा विमानं पुष्पकं नाम सर्वरत्नविभूषितम्। परेण तपसा लेभे यत्कुबेरः पितामहात् कुबेरमोजसा जित्वा लेभे तद्राक्षसेश्वरः। इह मृगसमायुक्तैः कार्तस्वरहिरण्मयैः सुकृतैराचितं स्तम्भैः प्रदीप्तमिव च श्रिया। मेरुमन्दरसंकासैरुल्लिखद्भिर्वाम्बरं कूटागारैः शुभाकारैः सर्वतः समलङ्कृतम्। ज्वलनार्कप्रतीकाशं सुकृतं विश्वकर्मणा हेमसोपानसंयुक्तं चारुप्रवरवेदिकम्। जालावाताय नैऋत्यं काञ्चनैः स्फाटिकैरपि इन्द्रनीलमहानीलमणिप्रवरवेदिकम्। विद्रुमेण विचित्रेण मणिभिश्च महादनैः निस्तुलाभिश्च मुक्ताभिस्तलेनाभिविराजितम्। चन्दनेन च रक्तेन तपनीयनिभेन च सुपुण्यगन्धिना युक्तमादित्यतरुणोपमम्। कूटागारैर्वराकारैर्विविधैः समलङ्कृतं विमानं पुष्पकं दिव्यमारुरोह महाकपिः।
तत्रस्थः स तदा गन्धं पानभक्षान्नसम्भवं दिव्यं सम्मूर्छितं जिग्रद्रूपं तमिवानिलम् सगन्धस्थं महासत्त्वं बन्धुर्बन्धुमिवोत्तमम् इतये हि च्युवाचेव तत्र यत्र स रावणः ततस्तां प्रस्थितः शालां ददर्श महतीं शुभां रावणस्य मनः कान्तामिव वरस्त्रियम् मणिसोपानविकृतां हेमजालाविराजितां स्फाटिकैरावृततलां दन्तां तरितरूपिकाम् मुक्ताभिश्च प्रवालैश्च रूप्यचामीकरैरपि विभूषितां मणिस्तम्भैः सुबाहुस्तम्भभूषिताम् समैरुजुभिरत्युच्चैः समं तात्सु विभूषितैः स्तम्भैः पक्षैरिवात्युच्चैर्दिवं सम्प्रस्थितामिव महत्या कुतयास्तीर्णां पृथिवीलक्षणाङ्कया पृथ्वीमिव विस्तीर्णां सराष्ट्रगृहमालिनीम् नादितां मत्तविहगैर्दिव्यगन्धादिवासितां पराद्यास्तरणोपेतां रक्षोधिपनिषेविताम् धूम्रामगरुधूपेन विमलां हंसपाण्डुरां चित्रां पुष्पोपहारेण कल्माषीमिव सुप्रभां मनः संह्लादजननीं वर्णस्यापि प्रसादिनीं तां शोकनाशिनीं दिव्यां श्रियः सञ्जननीमिव इन्द्रियाणीन्द्रियार्थैश्च पञ्चविरुत्तमैः तर्पयामास मातेव तदा रावणपालिता स्वर्गोऽयं देवलोकोऽयमिन्द्रस्येयं पुरी भवेत् सिद्धिर्वेयं परा हि स्यादित्यमन्यत मारुतिः प्रध्यायतैवापश्यत् प्रदीपांस्तत्र काञ्चनान् धूर्तानिव महाधूर्तैर्देवनेन पराजितान् दीपानां च प्रकाशेन तेजसा रावणस्य च अर्चिर्भिर्भूषणानां च प्रदीप्तेत्यभ्यमन्यत ततोऽपश्यत् कृदासीनं नानावर्णाम्बरस्रजं सहस्रं वरनारीणां नानावेशविभूषितम् परिवृत्ते अर्धरात्रे तु पाननिद्रावशं गतं क्रीडित्वोपरतं रात्रौ सुष्वापबलवत्तदा तत्प्रसुप्तं विरुरुचे निःशब्दान्तरभूषणं निःशब्दहंसभ्रमरं यथा पद्मवनं महत् तासां संवृतदन्तानि मीलिताक्षाणि मारुतिः अपश्यत् पद्मगन्धीनि वदनानि सुयोषिताम् प्रबुद्धानीव पद्मानि तासां भूत्वा क्षपाक्षये पुनः संवृतपत्राणि रात्राविव बभुस्तदा
इमानि मुखपद्मानि नियतं मत्त षट्पदाः अम्बुजानीव फुल्लानि प्रार्थयन्ति पुनः पुनः इति च मन्यत श्रीमानुपपत्या महाकपिः मेनेः गुणतस्तानि समानि सलिलोद्भवैः सा तस्य सुशुभे शाला ताभिः स्त्रीभिर्विराजिता सारदीव प्रसन्ना द्यौस्ताराभिरभिशोभिता स च ताभिः परिवृतः सुशुभे राक्षसाधिपः यथा ह्युडुपतिः श्रीमांस्ताराभिरभिसंवृतः यास्यवन्ते अम्बराताराः पुण्यशेषसमावृताः इमास्ताः सङ्गताः कृत्स्ना इति मेने हरिस्तदा ताराणामिव सुव्यक्तं महतीनां सुभाषिषां प्रभावर्णप्रसादाश्च विरेजुस्तत्र योषिताम् व्यावृत्तगुरुपीनस्रक्प्रकीर्णवरभूषणाः पानव्यायामकालेषु निद्रापहृतचेतसः व्यावृत्ततिलकाः काचिदुद्भ्रान्तनूपुराः पार्श्वे गलितहाराश्च काचित् परमयोषितः मुक्ताहारावृतास्यान्याः काचिद्विस्रस्तवाससः व्याविद्धरसनादामाः किशोर्य इव वाहिताः सुकुण्डलधरास्यान्या विच्छिन्नमृदितस्रजः गजेन्द्रमृदिताः फुल्ला लता इव महावने चन्द्रां सुकिरणाभास्य हाराः कासां चित्तुत्कटाः हंसा इव बभुः सुप्ताः स्तनमध्येषु योषिताम् अपरासां च वैडूर्याः कादम्बा इव पक्षिणः हेमसूत्राणि चान्यासां चक्रवाका इव भवन् हंसकारण्डवाकीर्णा चक्रवाकोपशोभिताः आपगा इव तारेजुर्जगनैः पुलिनैरिव किङ्किणीजालसंकोशास्ता हैमविपुलाम्बुजाः भावग्राहा यशस्थिराः सुप्तास्नद्यैव बभुः मृदुष्वङ्गेषु कासांचित्कुचाग्रेषु च संस्थिताः बभूवुर्भूषणानीव शुभाभूषणराजयः अंशुकान्ताश्च कासांचिन्मुखमारुतकम्पिताः उपर्युपरि वक्त्राणां व्याधूयन्ते पुनः पुनः ताः पताका इवोद्धूताः पत्नीनां रुचिरप्रभाः नानावर्णः सुवर्णानां वक्त्रमूलेषु रेजिरे ववल्गुश्चात्र कासांचित्कुण्डलानि शुभार्चिषाम् मुखमारुतसंसर्गान् मन्दं मन्दं सुयोषिताम् शर्करासवगन्धैश्च प्रकृत्या सुरभिः सुखः तासां वदननिःश्वासः सिषेवे रावणं तदा रावणाननशङ्काश्च
काशीद्रावणयोषितः मुखानि स्म सपत्नीनामुपाजिग्र पुनः पुनः अत्यर्थं सक्तमनसो रावणेतावरस्त्रियः अस्वतन्त्राः सपत्नीनां प्रियमेवाचरं तदा बाहूनुपनिधायान्याः पारिहार्य विभूषितान् अंशुकानि च रम्याणि भ्रमदास्तत्र शिशिरे अन्या वक्षसि चान्यस्यास्तस्याः काचित् पुनर्भुजम् अपरा त्वं कमन्यस्यास्तस्याश्चाप्यपरा भुजौ ऊरु पार्श्वकटिपृष्ठमन्योन्यस्य समाश्रिताः परस्परनिविष्टाङ्ग्यो मदस्नेहवसानुगाः अन्योन्यस्याङ्गसंस्पर्शा प्रीयमाणाः सुमध्यमाः एकीकृतभुजाः सर्वाः सुषुपुस्तत्र योषितः अन्योन्यभुजसूत्रेण स्त्रीमाला ग्रथिता हि सा मालेव ग्रथिता सूत्रे सुशुभे मत्तषट्पदा लतानां माधवे मासि फुल्लानां वायुसेवनात् अन्योन्यमालाग्रथितं संसक्तकुसुमोच्चयम् व्यतिवेष्टितसुस्कन्दमन्योन्यभ्रमराकुलम् आसीद्वनमिवोद्धूतं स्त्रीवनं रावणस्य तत् उचितेष्वपि सुव्यक्तं न तासां योषितां तदा विवेकः शक्या धातुं भूषणां गाम्बरस्रजाम् रावणे सुखसंविष्टे ताः स्त्रियो विविधप्रभाः ज्वलन्तः काञ्चनादीपाः प्रैक्षन्ता निमिषा इव राजर्षिपितृदैत्यानां गन्धर्वाणां च योषितः राक्षसानां च याः कन्यास्तस्य कामवशं गताः युद्धकामेन ताः सर्वा रावणेन हृताः स्त्रियः समदा मदनेनैव मोहिताः काचिदागताः न तत्र काचित् प्रमदाः प्रसह्य वीर्योपपन्नेन गुणेन लब्धाः न चान्यकामापि न चान्यपूर्वा विना वरार्हां जनकात्मजां ताम् न चाकुलीना न च हीनरूपा न दक्षिणा नानुपचारयुक्ता भार्या भवत्तस्य न हीनसत्त्वा न चापि कान्तस्य न कामनीया बभूव बुद्धिस्तु हरीश्वरस्य यदीदृशी राघवधर्मपत्नी इमा यथा राक्षसराजभार्याः सुजातमस्येति हि साधुबुद्धेः पुनश्च सोऽचिन्तयदार्थरूपो ध्रुवं विशिष्टा गुणतो हि सीता अदायमस्यां कृतवान् महात्मा लङ्केश्वरः कष्टमनार्य कर्म इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये
सुन्दरकाण्डे नवमः सर्गः।